ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यतोऽन्वयातितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि। धर्म प्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखातामृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेदि तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिदामानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षितां तमोदं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनाम्। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुदा स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोऽभिनशितैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतैर्मखद्भिर्ययिमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृष्य भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीकरे नमः श्रीकरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ विंशतितमोऽध्यायः। शौनक उवाच महिं प्रतिष्ठा मध्यस्य सौते स्वायम्भुवो मनुः कान्यन्वदिष्टद्वाराणि मार्गाय वरजन्मनां क्षत्ता महाभागवतः कृष्णस्यैकान्तिकः सुहृत् यस्तत्याजाग्रजं कृष्णे सापत्यमखवानिति द्वैपायनादनवरो महित्वे तस्य देहजः सर्वात्मनाश्रितः कृष्णं तत्परांश्चाप्यवन्नुव्रतः किं मन्वपृच्छन् नेत्रेयं विरजास्तीर्थसेवया उपगम्य कुशावर्त आसीनं तत्त्ववित्तमं तयो संवदतो सुध प्रवृत्ताख्यमलाकदाः आपो गङ्गा इवाह्ननीर्हरे पादाम्बुजाश्रयाः तानः कीर्तय भद्रं ते कीर्तन्योदारकर्मणः रसज्ञः को नु तृप्येद हरिलीलामृतं पिबन् एवमुग्रश्रवा पृष्ट ऋषिभिर्नैमिषायनैः भगवत्यर्पिताध्यात्म स्थानाः श्रूयतामिति। सूत उवाच हरे धृतक्रोडतनोत्वमायया निशम्य गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवज्ञया हदं सञ्जातहर्षो मिनिमाह भारतः। विदुर उवाच प्रजापतिपति सृष्ट्वा प्रजासर्गे प्रजापति किमारभत मे ब्रह्मन् प्रब्रूह्यव्यक्तमार्गयवत् ये मरीच्यादयो विप्रा यस्तु स्वायम्भुवो मनुः ते वै ब्रह्म आदेशात् कथमेदभावयन् सद्वितीया किमसृजन् स्वतन्त्रा उदकर्मसु आहोस्वित् संहता सर्व इदं समकल्पयन्। मैत्रेय उवाच दैवेन दुर्वितर्केण
परेणान्निमिषेण च जादक्षोभाद् भगवतो महानासीत् गुणत्रयात् रजप्रधानं महस्त्रीलिङ्गो दैवचोदितात् जातससर्जद्भूतादिर्विजया वियदादीनि पञ्चशः तानि चैकैकशः स्रष्टुमसमर्थानि भौतिकं संहत्य दैवयोगेन हैममण्डमवासृजन् शोषयिष्टाब्दिसलिले आण्डकोशो निरात्मकः साग्रं वै वर्षसहस्रम् अन्ववासीतमीश्वरः तस्य नाभेरुभूत्पद्मं सहस्रार्कोरुदीदिः सर्वजीवनिकायौको यत्र स्वयं बभूत्स्वराट् सोऽनुविष्टो भगवदाय शेदे सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वयां ससर्जजायया विद्यां पञ्चपर्वाणमग्रदः तामिश्रमन्ददामिश्रं तमो मोहो महातमकां विससर्जात्मनः कायं नाभिनन्दं स्तमोमयं ग्रहृर्हुर्यक्षरां शंसि रात्रिं चतुर्समुद्भवां क्षुत्तद्भ्यामुपसृष्टां स्तेतं जग्दुर्मविद्रुद्रुवुः मां रक्षतैनं जक्षद्वद् इत्युच्योषद्युदर्दिदाकां देवस्थानाकसंविघ्नो मां रक्षद अहो मे यक्ष रक्षांसि प्रजासूयं बभूविद देवता प्रभयाया दिव्यन् प्रमुखतोत्सृजत् ते अर्हार्हशुर्देवयन्दो विसृष्टां तां प्रभामहकां देवो देवाक्षकनतः सृजति स्वानिलोलुपान् त एनं लोलुपतया मैथुनायाभिपेदिरे तदोहसन् स भगवान् असुरर्नैरिरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीदपरात्पतद् स उपव्रज वरदं प्रपन्नार्तिहरं हरिं अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनं पाहि मां परमात्मंस्ते प्रेषणेनासृजं प्रजाः तायिमाय विदुं पावाम् उपाक्रामन्ति मां प्रभो त्वमेव किल लोकानां क्लिष्टानां क्लेशनाशनः त्वमेव क्लेशदस्तेषाम् अनासन्नपदां तव सोऽवधार्यास्य कार्पण्यं विविक्ताध्यात्मदर्शनः विमुञ्जात्मतनुं घोराम् इत्युक्तो विमुमोजः तां क्वणच्चरणाम्भोजां मदविह्वललोचनां काञ्जीकलापविलसदुकूलछन्नरोधसम् अन्योन्यश्लेषयो तुङ्ग निरन्तरपयोदरां सुनासां सुद्विजां स्निग्धं हसाहासलीलावलोकनाम् कुहन्तीं व्रीडयोत्मानं नीलाळकवरूदीनीम् उपलभ्यासुराधर्म सर्वे समुमुः स्त्रियम् अहो रूपमहो धैर्यम् अहो अस्या नवं वयः मध्ये कामयमानानाम् अगामेव विसर्पति विदर्कयन्दो बहुधा तां सन्ध्यां प्रमदाकृतिम् अभिसम्भाव्य विसृम्भात् परिपृच्छन् कुमेधसकां काशिकस्यासिरोम्बोवु को वार्तस्त्रेत्र भामिनी रूपद्रविणपण्येन दुर्भगानो विबाधसे या वा काचित्त्वबले दिष्ट्या संदर्शनं तव उत्सुनोक्षीक्षणामानां कन्दुक्क्रीडया मनका नैकत्र ते जयति शालिनि पादपद्मं क्नन्द्यामुकूकद्रतलेन परत्पदङ्गं मद्यं विषीदति बृहत्स्तनभारभीदं शान्देवदृष्टिरमला सुखिशा समूहः इति सायं सन्ध्याम् असुरा प्रमदायतीं प्रलोभयन्तीं जगृहुर्मत्वा मूढधियस्त्रियं प्रहस्य भावगम्भीरं चिक्रन्द्यात्मानमात्मना कान्द्या ससर्ज भगवान् गन्धर्वाप्सरसाङ्गणान् विससर्ज तनुं तां वै ज्योत्स्नां कान्तिमतीं प्रियां तयेव चाददु प्रीत्या विश्वावसु पुरोगमागां सृष्ट्वा भूतपिशाचांश्च भगवानात्मतदिन्द्रिणां दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ जगृहुस्तद्विदृष्टां तां जृम्भणाख्यां तनुं प्रभोः निद्रामिन्द्रियविक्लेदो यया बोधेषु दृश्यते यो येनोचिष्टां दर्शयन्ति तन्मुदादं त्वचक्षते ऊर्जस्वन्दं मन्यमान
आत्मानं भगवानजः साध्यान् गणान् पितृगणान् परोक्षेणासृजत् प्रभुः द आत्मसर्गं तं कार्यं पितरप्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्विनतन्वदे सिद्धान् विद्याधरांश्चैव तिरोधानेन सोऽसृजत् तेभ्यो दत्तात्ममात्मानम् अन्तर्धानाख्यमद्भुतम् स किन्नरान् किं पुरुषान् प्रत्यात्मेनासृजत् प्रभुः मानयन्नात्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहुरूपं त्यक्तं यत्परमेष्टिना मिथुनीभूय गायन्त समेवोषसि कर्मभिः देहेन वै भोगवदोषयानो बहुचिन्तया सर्गेऽनुपचिते क्रोधात् उत्सर्जत् स तद्वपुः ये हीयन्दामुदक्लेशाम् अहय्यस्तेऽङ्गजज्जिरे सप्तर क्रूरा नागा भोगोरुकन्दराः स आत्मानं मन्यमानः कृतकृत्यमिवात्मभुः तदा मनुन् ससर्जान्ते मनसा लोकभावनान् तेभ्ये सोत्मसृजन् स्वीयं पुरं पुरुषात्मवान् तां दृष्ट्वा ये पुरा सृष्टा प्राशंसं सुप्रजापतिम् अको येद जगत्सृष्टु सुकृतं वद मे कृतं प्रतिष्ठिता क्रिया यस्मिन् सागं मन्नमदामहे तपसा विद्यया युक्तो योगेन सुसुमादिना ऋषिर्हृषीकेश ससर्जा विमदा प्रजाका तेभ्यश्चैकैकशस्वस्य देहस्यांशमदादजक यत्तत्समाधियोगर्देत् तपो विद्या विरक्तिमद् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे विंशतितमोऽध्यायः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।